यम् उमापतये करतलकरपृष्ठाभ्याम् नमः। ॐ सदाशिवाय हृदयाय नमः। नम् गङ्गाधराय शिरसे स्वाहा। मं मृत्युञ्जयाय शिखायै वषटे। शिं शूलपानये कवचाय हुम्। वां पिनाकपानये नेत्रत्रयाय वौषटे। यम् उमापतये अस्त्राय फटे। भूर्भुवः सुवरोम् इति दिग्विमोकः। ऋषभ उवाच इत्येतत्परमम् शैवम् कवचम् व्याहृतम् मया। सर्वबाधाप्रशमनम् रहस्यम् सर्वदेहिनाम्। यः सदा धारयेन्मर्त्यः शैवम् कवचमुत्तमम्। न तस्य जायते क्वापि भयम् शम्भोरनुग्रहात्। क्षीणायुः प्राप्तमृत्युर्वा महारोगहतोऽपि वा सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति। सर्वदारिद्र्यशमनम् सौमाङ्गल्यविवर्धनम्। यो धत्ते कवचम् शैवम् स देवैरपि पूज्यते। महापातकसङ्घातैर्मुच्यते चोपपातकैः। देहान्ते मुक्तिमाप्नोति शिववर्मानुभावतः। त्वमपि श्रद्धया वत्स्य शैवम् कवचमुत्तमम्। धारयस्व मया दत्तम् सद्यः श्रेयो ह्यवाप्स्यसि। श्रीसूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्खम् महारावम् खड्गम् वारिनिषूदनम्। पुनश्च भस्म सम्मन्त्र्य तदङ्गम् परितो स्पृशत्। गजानाम् 600 द्विगुणस्य बलम् ददौ। भस्म प्रभावात् सम्प्राप्त बलैश्वर्यधृतिस्मृतिः। स राजपुत्रः शुशुभे शरदर्क इव श्रिया। तमाह प्राञ्जलिम् भूयः स योगी नृपनन्दनम्। एष खड्गो मया दत्तस्तपो मन्त्रानुभावतः। सितधारमिमम् खड्गम् यस्मै दर्शयसि स्फुटम्। स सद्यो म्रियते शत्रुः साक्षान् मृत्युरपि स्वयम्। अस्य शङ्खस्य निर्घादम् ये शृण्वन्ति तवाहिताः। ते मूर्च्छिताः पतिष्यन्ति न्यस्तशस्त्रा विचेतनाः। खड्गशङ्खाविमौ दिव्यौ परसैन्यविनाशनौ। आत्मसैन्यस्वपक्षाणाम् शौर्यतेजो विवर्धनौ। एतयोश्च प्रभावेन शैवेन कवचेन च 200 नागानाम् बलेन महतापि च। भस्मधारण सामर्थ्यात् शत्रुसैन्यम् विजेष्यसे। प्राप्य सिंहासनम् पित्र्यम् गोप्तासि पृथिवीमिमाम्। इति भद्रायुषम् सम्यगनुशास्य समातृकम्। ताभ्याम् सम्पूजितः सोऽथ योगी स्वैरगतिर्ययौ।